हृदय कमल मध्ये राजितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानंदरूपं प्रकृति विकृति शून्यं नित्यमानंदरूपं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः। षष्ठीतमः अध्यायः। श्री रामकृष्णः डॉक्टर सर्कारः च पञ्चाशीत्युत्तर अष्टादशशततमवर्षस्य अक्टोबर् मासस्य त्रयोविंशः दिनाङ्कः आश्वयुजशुक्लपूर्णिमा शुक्रवासरः। परमहंसः संप्रति श्यामपुकुरस्थभाटकगृहे अपराह्णे त्रिवादनसमये लघुबालकवत् तदा तदा डाक्टरः कदा आगच्छति समयः कः इति पृच्छन्नेव अस्ति। डाक्टर सर्कारः अद्य सायंकालानन्तरं आगच्छति। सायंकालः अभवत्। परमहंसः स्वस्य शय्यायाम् उपविश्य भगवत्याः ध्यानं नामजपं च कुर्वन्नस्ति। बहवः भक्ताः तस्य समीपे निःशब्दम् उपविष्टाः सन्ति। लाटुः, शशिः, शरच्चन्द्रः, लघुनरेनः, पल्टुः, भूपतिः, गिरीशः इत्यादयः तत्र उपविष्टाः सन्ति। स्टार् थियेटरस्य रामतारणः इत्येषः गिरीशेन साकम् आगतः अस्ति। सः गातुमस्ति। कतिपयनिमेषाणामनन्तरं डाक्टर् सर्कारः अपि आगत्य एकत्र उपविष्टवान्। डाक्टर् सर्कारः परमहंसम्। ह्यः रात्रौ त्रिवादनसमये वृष्टिः आरब्धा। तदा भवतः प्रकोष्ठस्य वातायनस्य द्वाराणि पिहितानि सन्ति वा न वा इति अहं चिन्ताग्रस्तः अभवम्। श्रीरामकृष्णः तथा वा। शरीरं यावत्पर्यन्तं भवति तावत्पर्यन्तं तत्प्रति अवधानं दातव्यं भवति। किन्तु मम भासते यत् एतत् शरीरम् आत्मनः भिन्नम् इति। कामकाञ्चनासक्तिः
अस्मान् त्यक्त्वा गच्छति चेत् तदा आत्मा पृथक् देहः पृथक् इत्येतत् स्पष्टतया ज्ञायते। नारिकेलफले यदि जलं संपूर्णतया शुष्कं भवति तर्हि सारः पृथक् भवति, करंकः पृथक् भवति, तदा नारिकेलं कंपयामः चेत् टक टक इति शब्दः भवति, अथवा एतत् खड्गः च तस्य कोशः च इव। खड्गकोशः पृथक् वस्तु, खड्गः पृथक् वस्तु। गिरीशः भक्तान् पण्डितशशधरः एतं परमहंसं भवान् यदा समाधौ भवति तदा मनः देहं प्रति प्रवर्तयति चेत् रोगस्य उपशमनं भवति इति अवदत्। किन्तु केवलं अस्थिमांसादीनां एकः स्यूतमात्रः एषः देहः इति भावावस्थायाम् एषः ज्ञातवान्।